गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहित मना भूत्वा शृणुष्व कवचं शुभम् श्रुत्वैतत् दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेव निशेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखम् षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षोगणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमेमां सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानाम् अधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोकेशः त्रिनेत्रो लोचने वतु भ्रूयुग् गिरीश पा कर्ण पा महेशर नासीका मे महादेव ओष्ठ पा वृषधवज जिह्वां मे दक्षिणामूर्ति वतु वृत्युंजय मुखम पा कंठम मे नागभूषण पातु त्रिशूली पात्रूलिद मम स्तनौ पा उदरम जगदीशर नाभिम पा विक्ष पार्शो मे पार्वतीपति कटिदय गिरीशो मे पृष्ठ मे प्रमता महेशर पा पातु, ममोरु पा भैरव जानुनी मे जगद्धर्ता जंघे मे जगदंबिका पाद मे सतत पा लोकवंद्य सदाशिविरीश मे भारा पा सुम मृत्युंजयो मयुष्य चिंत मे गणनायक सर्वांगं मे सदा पा काल सदाशिव एत कवचं पुण्य देवतांच दुर्लभं